ओम स्वस्ति राज्य प्रजानं सुशांतिर्भवतु। महामंगले प्रथमासे कार्तिकमासे कृष्णे पक्षे अद्य सप्तम्यायां महापुण्यदिवसे महाविनायक पंचदेवतापीठे संसारे सर्व उपद्रव बात्या सर्व उपद्रव शांति निमित्तं संसार कल्याण हेतवे ग्रहरिष्टादि खंडन निमित्तं सर्वे जनानां आयुरारोग्य धनधान्य प्राप्ति निमित्तं संसार कल्याण हेतवे महाविनायक पंचदेवता पीठे अखंड प्रज्वलित दीपं समर्पयामि। महाविनायक पंचदेवताभ्यो नमो नमः। संसार कल्याण हेतवे सर्वमंगल हेतवे विश्व कल्याण हेतवे शांति प्राप्ति निमित्तं अखंड प्रज्वलित दीपं समर्पयामि। वर्तमान समये सर्व बाधा विघ्न क्लेश पीड़ा परिहार निमित्तं श्री महाविनायक चरणामृतदीपं समर्पयामि। नमः शिवाय। महाविनायक पंचदेवताभ्यो नमः। गणे नारायणे रुद्रे अंबिके भास्करे तथा भिन्न भिन्न न कर्तव्यं पंचदेव।